ओं नमो भगवते वासुदेवाय। श्रीशुक उवाच अत्रानुवर्ण्यते भीक्ष्णं विश्वात्मा भगवान् हरिः यस्य प्रसादजो ब्रह्मा रुद्रः क्रोधसमुद्भवः त्वन्तु राजन्मरिष्येति पशुबुद्धिमिमां जहि न जातः प्रागभूतोऽद्य देहवत्त्वन्न नङ्क्ष्यसि न भविष्यसि भूत्वा त्वं पुत्रपौत्रादिरूपवान् बीजाङ्कुरवद्देहादेर्व्यतिरिक्तो यथा नलः स्वप्ने यथा शिरश्छेदं पञ्चत्वाद्यात्मनः स्वयं यस्मात् पश्यति देहस्य तत आत्मा ह्यजोमरः घटे भिन्ने यथाकाश आकाशस्याद्यथा पुरा एवं देहे मृते जीवो ब्रह्म सम्पद्यते पुनः मनस्सृजति वै देहान् गुणान् कर्माणि चात्मनः तन्मनस्सृजते माया ततो जीवस्य संसृतिः स्नेहाधिष्ठानवर्त्यग्निसंयोगो यावदीयते ततो दीपस्य दीपत्वमेवं देहकृतो भवः रजः सत्त्वतमो वृत्त्या जायतेऽथ विनश्यति न तत्रात्मा स्वयं ज्योतिर्यो व्यक्ताव्यक्तयोः परः आकाश इव चाधारो ध्रुवोऽनन्तोपमस्ततः एवमात्मानमात्मस्थमात्मनैवामृषप्रभो बुद्ध्यानुमानगर्भिण्या वासुदेवानुचिन्तया चोदितो विप्रवाक्येन न त्वां धक्ष्यति तक्षकः मृत्यवो नोपधक्ष्यन्ति मृत्यूनां मृत्युमीश्वरम् अहं ब्रह्म परं धाम ब्रह्माहं परमं पदम् एवं समीक्षन्नात्मानमात्मन्याधाय निष्कले दशन्तं तक्षकं पादे लेलिहानं विशाननैः न द्रक्ष्यसि शरीरं च विश्वं च पृथगात्मनः एतत्ते कथितं तात यथात्मा पृष्टवान् नृप हरेर्विश्वात्मनश्चेष्टां किं भूयः श्रोतुमिच्छसि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे ब्रह्मोपदेशो नाम 5मोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।